श्री पद्मावती स्तोत्रम् विष्णुपत्नी जगन्माता विष्णुवक्षस्थलस्थिते पद्मासने पद्महस्ते पद्मावती नमोऽस्तु ते वेङ्कटेशप्रिये पूज्ये क्षीराब्धितनये शुभे पद्मे रमे लोकमातः पद्मावती नमोऽस्तु ते कल्याणीकमले कान्ते कल्याणपुरनायिके कारुण्यकल्पलतिके पद्मावती नमोऽस्तु ते सहस्रदलपद्मस्ते कोटिचन्द्रनिभानने पद्मपत्रविशालाक्षि पद्मावती नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वमङ्गलदायिनी सर्वसम्मानिते देवी पद्मावती नमोऽस्तु ते सर्वहृदहरावासे सर्वपापभयापहे अष्टैश्वर्यप्रदे लक्ष्मि पद्मावती नमोऽस्तु ते दे। देहि मे मोक्षसाम्राज्यं देहि त्वत्पाददर्शनम् अष्टैश्वर्य मे देहि पद्मावति नमोऽस्तु ते नक्रश्रवणनक्षत्रे कृतो द्वाहमहोत्सवे कृपया पाहिना पद्मे त्वभक्तिभरितान् रमे इन्दिरे हेमवर्णाभे त्वां वन्दे परमात्मिकां भवसागरमग्नं मां रक्ष रक्ष महेश्वरी कल्याणपुरवासिन्यै नारायण्यै श्रियै नमः श्रुतिस्तुतिप्रगीतायै देवदेव्यै च मङ्गलम्